श्रीगणेशाय नमः। श्रीसरस्वत्यै नमः। श्रीवेदपुरुषाय नमः। गुरुर्ब्रह्मा गुरुर्विष्णु गुरुर्देवो महेश्वरः। गुरुः साक्षात् परब्रह्म तस्मै श्रीगुरवे नमः। हरिः ॐ। रेचं वाचं प्रापतिये मानो जाजोः प्रापतिये सामप्राणं प्रापतिये चक्षुः शिरोत्तरं प्रापतिये वागोजाः साहौ जो मायि प्राणापानौ जन्मेच्छिदरं चक्षुषो हृदयस्य मनसो वाति तृण्णं बृहस्पतिं मे तद्ददातु शन्नो भवतु भुवनस्यादस्पतिः भूर्भुवः स्वः। कयानश्चितर आभुवदूते सदा वृधः सखा कयाशतिष्ठया व्रेता कस्त्वास्त्रियो मदानामग्गो हिष्ठो मत्सबन्धसः दृढाचिदारुजे वसु अभिखुडः सखीनामविता जर्तरेणाम् शतं भवास्यूतिभिः कयात्वन्न ऊत्याभिरमन्दसे वृखन्न कया स्तोत्रभिः आभर इन्द्रो विश्वस्य राजते शन्नो अस्तु द्विपदे शञ्चादुपदे शन्नो मित्रः शं वरुणः शन्नो भवतु वर्जमा शन्न इन्द्रो बृहस्पतिः शन्नो विष्णुरुक्रमः शन्नो वातः पवताग्गो शन्नस्तपतो सूर्यः शन्नः कनकराद्देवः पर्जन्यो अभिवर्षतु अहर्निशं भवन्तु नः शग्गो रात्रेः प्रतिधीयताम् शन्न इन्द्राग्नि भवतामवोभिः शन्न इन्द्रावरुणा रातोभिः शन्न इन्द्रापूखणा वाजसातौ शमिन्द्रा सोमासु विताय शञ्जोः शन्नो देवीरविष्टय आपो भवन्तु पीतये संजोरविसरवन्तु नः स्योना पृथिवीनो भवान् रक्षरा निवेशनि गच्छानः शर्म सप्रथाः आपोष्ठामयो भुवस्तान ऊर्जे दधातन महेरणाय चक्षसे जो वः शिवतमो रसस्य भाजयते हनः उशतीरिव मातरः तस्मा अरङ्गमामवोजसि यक्षयाय जिन्वथ आपो जनयथा च नः द्यौः शान्तिरन्तरिक्षगो शान्तिः पृथिवी शान्तिरापः शान्तिरोषधयः शान्तिः वनस्पतयः शान्तिर्विश्वे देवाः शान्तिर्ब्रह्म शान्तिः सर्वज्ञो शान्तिः शान्तिरेव शान्तिः सामा शान्तिरेधि धृते दृग्गो हमामितरस्य मा चक्षुषा सर्वाणि भूतानि समीक्षन्तम् मित्रस्याहं चक्षुषा सर्वाणि भूतानि समीक्षे मित्रस्य चक्षुषा समीक्षामहे धृते दृग्हमा ज्योक्ते सन्दर्शि दिव्या संज्योक्ते सन्दर्शि दिव्यासं नमस्ते हरसे शोचिके नमस्ते अस्वर्चिके अन्यास्ते असमत्ता बन्धुहेतयः पावको अस्मभियज्ञो शिवो भव नमस्ते अस्तुभ्रीयुते नमस्ते स्तनज्ञवे नमस्ते भगवन्नस्तु जातः स्वः समीहसे जातो यतः समीहसे ततो नो अभयं गुरु शन्नः गुरुप्रजाभ्यो भयन्नः पशुभ्यः सुमित्रियान आप ओषधयः सन्तु दुर्मित्रियास्तस्मै सन्तु जोऽस्मान् द्वेष्टिरं च वायन्तु विखमाः तच्चक्षुर्देवहिताम्बुरस्ताच्छकरामुच्चारत पश्येम शरदः शतं जीवेम शरदः शतज्ञो शृणुयाम शरदः शतं प्रब्रवाम शरदः शतमदीनाः स्याम शरदः शतं भूयश्च शरदः शतात् हरिः ॐ।